हरिः ओम स्वस्ति श्री गणेशाय नमः ओम श्री सरस्वत्यै नमः ओम श्री परमात्मने नमः अथ देव्याः कवचम् ओम अस्य श्री चंडी कवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः चामुंडा देवता अंगन्या सोक्त मातरो बीजं दिग्बंध देवतास्तत्त्वं श्री जगदम्बा प्रीत्यर्थे सप्तशती पाठांगत्वेन पाठे विनियोगः ओम नमः चंडिकायै मार्कण्डे उवाच ओम यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कश्चिदाख्यातं तन्मे ब्रूहि पितामह ब्रह्मोवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चंद्रघण्टेति कूष्माण्डेति चतुर्थकं पंचमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धिदात्रे च नवदुर्गः प्रकीर्तिताः उक्तानेतानि नामानि ब्रह्मणेव महात्मना अग्निनादयमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयार्थः शरणं गताः न तेषां जायते किञ्चित् शुभं नृणशङ्करे नापदं तस्य पश्यामि शोकदुःखमयं निः यस्तु भक्त्या स्मृता नूनां तेषां वृद्धि प्रजायते ये त्वां स्मरन्ति देवे श्रीरक्षसे तान् संशयः प्रेतसस्तारु चामुण्डा वाराही महिषासना इन्द्रियगतसमारूढा वैष्णवी करुणासना माहेश्वरी वृषारूढा कौमारिषिकिवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता इत्येता मातरः सर्वाः सर्वयोगसमन्विताः नानावर्णशोभाढ्या नानारत्नोऽपि शोभिताः दृश्यन्ते रथमारूढा देव्यः क्रोधसमाकुलाः शङ्खं चक्रं गदां शक्तिं हलं च मृषलायुधं खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च सारङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानां भयाय च धारयन्त्यायुधा नित्यं देवानां च हिताय वै नमस्ते सु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनि त्राहि मां दे दुष्प्रेक्षे शत्रूणां भयवर्धिनि प्राच्यां रक्षतु मामेन्द्रि आग्नेयामग्ने देवता दक्षिणेवतु वाराहि नैर्त्यां खड्गधारिणि प्रतीचां वारुणि रक्षे वायुभ्यां मृगवाहिनि उदीचां पातु कौमारि ऐशान्यां शूलधारिणि ऊर्ध्वं ब्रह्माणि मे रक्षे दस्ताद् वैष्णवी तथा एवं दश दिशो रक्षे चामुण्डा संवाहना जया मे जागृतः पातु विजया पातु पृष्ठतः अजिता वां पार्श्वे तु दक्षिणे चापराजिता शिखा मध्योतिनि रक्षे मामूर्धनि व्यवस्थता मालाधरि ललाटे च प्ररक्षे च सस्विनि त्रिनेत्रा च प्रोर्मध्ये यं घण्टा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्ध्वार्वासिनि कपोलोकालिका रक्षेत् कर्णमूले तु साङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे च मृत्कला जिह्वायां च सरस्वती दन्तान् रक्षतु कौमारे कण्ठदेशे तु चण्डिका घण्टिकां चतुर्घण्टा च महामाया च तालुके कामाक्षे जिबुकं रक्षेर्वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहि कण्ठे नलकां नलकोपरि स्कन्धयो खड्गिनी रक्षेद् बाहू मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेद् अम्बिका चाङ्गुलीषु च नखाञ्चूलेश्वरी रक्षे कुक्षो रक्षेत् कुलेश्वरी स्तनो रक्षेन् महादेवी मनसो विनाशिनी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा पूतना कामिका मेढ्रं गदे महिषिवाहिनि कट्यामकुति रक्षे जानुनी विन्दिवासिनि जङ्गे भामला रक्षे सर्वकामप्रदायिनि गुल्फयोर्नारसिंही च पादपृष्ठे तु तेजसि पादाङ्गुलीषु सिरि रक्षेत् पादाधस्थलवासिनि नखान्धष्ट्राङ्गराली च केशाचोर्ध्वकेशिनि रोमकोपेषु कोपीरि त्वचं वागीश्वरी तथा रक्तमज्जावसामांसा न्यस्ति मेदांसि पार्वति अन्त्राणकाल रात्रि च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कपे चूर्णामणिस्तथा ज्वालामुखी नखज्वालामवेद्या सरसन्धिषु शुक्रं ब्रह्माणि मे रक्षे छायां छत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्षेन्मे धर्मधारिणि प्राणापानौ तथा व्यानम् उदानं च समानकं वज्रहस्ताचरे मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दस्पर्शे च योगिनी सत्त्वं रजस्तमश्चैव रक्षे नारायणी सदा आयुरक्षतु वाराही धर्मं रक्षतु वैष्णवी यशः कीर्तिं च लक्ष्मीं च धनं
विद्यां च चक्रणि गोत्रमिन्द्राणि मे रक्षेत् पशुम्ने रक्षितण्डिके पुत्रान् रक्षेन् महालक्ष्मीन् भार्यां रक्षतु भैरवी पन्थानं सुपुता रक्षेन् मार्गं क्षेम करितदा राजद्वारे महालक्ष्मीन् विजया सरतः सदा रक्षाहीनं तु अतिस्थानं वर्जितं कवतेन्तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनि पदमेकं न गच्छेतु यदिच्छेत् सुममात्मनः कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभश्च विजयः सारकामिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परमेश्वरि मृदुलं प्राप्स्यते भूतले पुमान् निर्भयो जाते मर्त्यः संग्रामेषु पराजितः त्रिलोके तु भवेत् पूज्य कवचेनावृतः पुमान् इदं तु देव्यः कवचं देवानामिपि दुर्लभं यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोकेषु पराजितः जीवेत् वर्षशतं सागरमपमृत्युवर्जितः नश्यन्ति व्याधाः सर्वे लूता स्फोटकादयः स्थावरं जङ्गमं चैव कर्तमं चापि अद्विषम् अविचाराणि सर्वाणि मन्त्रितानि भूतले भूतराखे चराश्चैव जल्जाश्चोपदेशिकाः सहजा गुल्जामाला डाकिनी शाकिनी तथा अन्तरिक्षचराघोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालाः कुष्माण्डाभैरवादयः नश्यन्ति दर्शनातश्च कवचैरिति सस्ते मानोन्नतिर्भवेद्राज्ञस्तेजो वृत्तिकरं परं यशसा वर्तते सोऽपि कीर्तिमण्डित भूतले जपे सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावद्भूमण्डलं दत्ते सशैलवर्णकान्नं तावत् तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रिकी देहान्ते परमं स्थानं यसुरेरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन स मोदते जय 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 श्री जगदम्बार्पणमस्तु अथ अर्गलास्तोत्रम् ओम अस्य श्री अर्गलास्तोत्रमन्त्रस्य विष्णु ऋषिः अनुष्टुप् छन्दः महालक्ष्मीर्देवता श्रीजगदम्बा प्रीतये सप्तशती पाठाङ्गत्वेन पाठे विनियोगः ओम नमश्चण्डिकायै मार्कण्डे उवाच ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा दात्री स्वाहा स्वधा नमोस्तुते जय तुम देवी चामुंडे जय भूतार्ति हारिणी जय सर्वगते देवी कालरात्रि नमोस्तुते मधुकैट पवित्रा विविधात्रि वरदे नमः रूपम देहि जयम देहि यशो देहि दिशो जहि महिषासुर निर्णासी भक्तानां सुखदे नमः रूपम देहि जयम देहि यशो देहि दिशो जहि रक्त बीज दे देवी चंड मुंड विनाशिनी रूपम देहि जयम देहि यशो देहि दिशो जहि शुंभश्चैन शुंभश्च धूम्राक्षस्य मर्दिनी रूपम देहि जयम देहि यशो देहि दिशो जहि वंदितांग्रिगे देवी सर्वसौभाग्यदायिनी रूपम देहि जयम देहि यशो देहि दिशो जहि अचिंत्य रूप चरते सर्वशत्रु विनाशिनी रूपम देहि जयम देहि यशो देहि दिशो जहि नतेभ्य श्रद्धा भक्त्या चंडिके दुर्धापहे रूपम देहि जयम देहि यशो देहि दिशो जहि स्तुत्यो भक्तिपूर्वं त्वां चंडिके व्याधिनाशिनी रूपम देहि जयम देहि यशो देहि दिशो जहि चंडिके सततं त्वां अर्चयन्ति हे भक्ततः रूपम देहि जयम देहि यशो देहि दिशो जहि देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपम देहि जयम देहि यशो देहि दिशो जहि विधेय दुषदां नाशं विधेय बलमुच्चकैः रूपम देहि जयम देहि यशो देहि दिशो जहि विधेय देवि कल्याणं विधेय परमां श्रियं रूपम देहि जयम देहि यशो देहि दिशो जहि सुरासुर शिरोरत्नं निकृष्ट चरणमिके रूपम देहि जयम देहि यशो देहि दिशो जहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं गुरु रूपम देहि जयम देहि यशो देहि दिशो जहि प्रचंड दैत्य दर्भग्ने चंडिके प्रदाय मे रूपम देहि जयम देहि यशो देहि दिशो जहि चतुर्भुजे चतुर्वक्त्र सस्तुते परमेश्वरि रूपम देहि जयम देहि यशो देहि दिशो जहि कृष्णेन सस्तुते देवी शश्वत भक्ता सदाम्बिके रूपम देहि जयम देहि हिमाचल सुदानाथ सस्तुते परमेश्वरी रूपम देहि जयम देहि यशो देहि दिशो जहि इंद्राणिपति सद्भाव पूजिते परमेश्वरी रूपम देहि जयम देहि यशो देहि दिशो जहि देवी प्रचंड दौर्दंड दैत्य दर्प विनाशिनी रूपम देहि जयम देहि यशो देहि दिशो जहि देवी भक्त जनोदाम दत्तानंदोदयमिके रूपम देहि जयम देहि यशो देहि दिशो जहि पत्नी मनोरमां देहि मनोरथानुसारिणी तारिणीं दुर्ग संसार सागरस्य कुलोद्भवम् इदं स्तोत्र पठित्वा तु मा स्तोत्रं पठेन् रः स तु सप्तसती संज्ञा वरमाप्नोति संपदाम् ओम जय जय श्री जगदम्बार्पणमस्तु ओम अस्य श्री कीलक मंत्रस्य शिव ऋषि अनुष्टुप् छन्दः श्री महासरस्वती देवता श्री जगदम्बा प्रीत्यर्थे सप्तसती पाठांगत्वेन कीलक पाठे विनियोगः ओम नमः चण्डिकायै मार्कण्डे उवाच
ओम विशुद्ध ज्ञान देहाय त्रिवेदी विद्युपचक्षुरे श्रेय प्राप्ति निमित्ताय नमः सोमार्थ धारिणे सर्वमेतत् जानी यान् मन्त्राणामिपि कीलकम् सोपक्षेम वाप्नोति सततम् जाप्य तत्परः सिद्ध्यन्तु चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तोताम् देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधम् तत्र न किञ्चिदपि विद्यते विना जापेन सिद्ध्येत सर्वचाटनादिकम् समग्राणपि सिद्ध्यन्ति लोकशङ्कामि मामरः कृत्वा निमन्त्रयामास सर्वमेमिदम् शुभम् स्तोत्रम् वैचण्डिका ओम जय जय श्री जगदम्बार्पणमस्तु ओम श्री दुर्गायै नमः प्रथमोऽध्यायः ओम प्रथम चरित्रस्य ब्रह्मा ऋषि महाकाली देवता गायत्री छंदः नंदा शक्ति रक्तदंतिका बीजम अग्निस्तत्त्वं ऋग्वेदः स्वरूपं श्री महाकाली प्रीत्यर्थे प्रथम चरित्र पाठे विनियोगः ध्यानम् ओम खड्गम चक्र गदेषु चाप परिगान शूलम्भुशूण्डीं शिरः शङ्कां सन्दधतीं करे श्रीनयनां सर्वाङ्गभूषावृतां नीलास्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तोत्स्वपि ते हरो कमलजो हन्तुं मधुं केटभम् ॐ महाकाल्यै नमः ॐ नमश्चण्डिकायै ॐ ऐं मार्कण्डे उवाच सावर्णी सूर्यतनयो यो मनो कथ्यते श्रमः निशामय तदुत्पत्तिं विस्तरात् गततो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावणेस्तनयो रवेः स्वारोचिषेन्द्रे पूर्वं चैत्रवंशनमुद्भवः सुरतो नाम राजा भूत् समस्ते चितिमण्डले तस्य पाले अतः सम्यक् प्रजाः पुत्राणि वोरसान् बभूवुः शत्रो भूपः कोला विध्वंसिनस्तदा तस्य तैर्भवति युद्धमतिप्रबलदण्डिनः न्यूनैरपि स तैर्युद्धे कोला विध्वंसिभिर्जितः ततः स्वपुरमायातो निर्देशाधिपोऽभवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः अमात्यर्भरभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशोबलं चापहृतं तत्रापि स्वपुरे ततः ततो मृगया व्याजेन हृतस्वाम्यः स भूपतिः एकाकी मारुह्य जगाम गहनं मुनं स तत्राश्रमद्राक्षी द्विजिवर्यस्य मेधसः प्रशान्तस्वापदाकीर्णं मुनिशिष्योपशोभितं तस्थौ कञ्चित् सकालं च मुनिना तेन सत्कृतः इतश्चेतश्च विचरस्तस्मुनि मुनिवराश्रमे सोचिन्त्यतदा तत्र ममत्वा कृष्णचेतनः मत्पूर्वैः पालितं पूर्वं मया हीनं पुनं हि तत् मद्भृत्यैस्तैर्सद्भृत्यैर्धर्मतः पालितेन वा न जाने स प्रधानो मे शूरहस्ते सदा मदः मम वैर्यष्टं यातः कान् भोगानुपलप्स्यते एवमानुगता नित्यं प्रसादधनभोजनैः कुर्वन्त्यन्यमहीभृताम् असम्यग् वैशीलैस्तैः कुर्वद्भिः सततं व्ययं सञ्चितः चोति दुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्शः स पृष्टस्तेन कस्मं भो हेतुश्चागमनेत्रकः सशोकेव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकर्ण्य वचस्तस्य भूपतेः प्रणयोदितं प्रत्युवाच स तं वै सह प्रश्रयावनतो नृपं वैश्य उवाच समाधिर्नाम वैश्योऽहमुत्पन्नो धन्नां कुले पुत्रदारे नृतश्च धनलोभाद साधुभिः विहीनश्च धनैर्दारैः पुत्रे राधाय मेदनं वनमभ्यागतो दुःखी निरस्तश्चाब्दबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलाकुशलात्मिकां प्रवृत्तिं स्वजनानां च दारणां चात्र संस्थितः
किम न तेषां गृहे क्षेमं अक्षेमं किम न सांप्रतं कथं ते किन्नु सद्वृत्ता दुर्वृत्ता किम् न मे सुताः राजोवाच यन्नस्तो भवान् लुब्धैः पुत्रदारादिभिर्धनैः तेषु किं भवतः स्नेहमनुबध्नाति मानसं वैश्युवाच एवमेतत् तथा प्राह भवान् अस्मत्कथं वचः किं करोमि न बध्नाति मम अनिष्टोर्धा मनः यैः सन्त्यज्य पितृस्नेहं लुब्धैः निरागतः पतिस्वजनहार्दं च हार्दि तेष्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत् प्रेम प्रवणं चित्तं विगणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनश्यं च जायते करोमि किञ्चिन्नमनस्ते स्वप्रेतिषु निष्ठुरम् ततस्तौ सवितौ विप्र तं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः कृत्वा तुतौ यथा न्याय्यथारं तेन संविदम् उपविष्टौ कथा काश्चित् चक्रतुर्वश्य पार्थिवो राजोवाच भगवस्त्वामहं प्रष्टुमिच्छाम्येकं वदस्व तद् दुःखायन्मे मनसः स्वचित्ताय तथा विना मम त्वं गतराजस्य राजाङ्गेषु कलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन् मुनिसत्तम अयं च निकृतः पुत्रे दारे वृत्ते ततोजितः स्वजनेन च सन्त्यक्तस्तेषु हार्दी तथाप्यति एवमेष तथाहं च द्वाप्यन्तत् दुःखितौ दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ तत्किमेतन् महाभाग यन्मोहो ज्ञानिनोरपि मासि च भवत्येषा विवेकान्धस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभाग याति चैवं पृथक् पृथक् दिवान्धा प्राणिनः केचित् रात्रा बन्धा सदा परे केचित् दिवा तदा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजः सत्यं किं तु ते न हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तं मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यत्ततोभयो ज्ञानेऽपि सति पश्येतान् पतङ्गान् चावचञ्चुषु कणमोक्षात् तान् मोहात् पीठिमानान् भिक्षुधा मानुषा मनुजव्याघ्रः साभिलासा सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतां निगमन पश्यसि तथापि मम तावर्ते मोहगर्ते निपातिताः महामायाप्रभावेण संसारस्थितिकारिणः तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः हरे चैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृशमोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगदे तच्चराचरं सैषा प्रसन्ना वरदा नृणां भवति मुक्ते सा विद्या परमा मुक्तेरहेतुभूता सनातनी संसारबन्धुहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन् का हि सा देवी महामायेति यां भवान् ब्रवीतिगदमुत्पन्ना सा कर्माश्चाच किं द्विज यत्प्रभावा च सा देवी यस्वरूपाय दुर्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदां वर ऋषिर्वाच नित्येव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयता मम देवानां कार्यसिद्ध्यर्थ माविर्भवति सा यदा उत्पन्नेत तदा लोके सा नित्यापि विधीयते योगनिद्रां यदा विष्णुं जगत्ये गाणवीकृते आस्ति ऋषेशमवचत्कल्पान्ते भगवान् प्रभु तदा द्वावसुरो घोरौ विख्यातौ मधुकैणवौ विष्णुकर्णमलोद्भूतौ हन्तुं मनर्माणमुद्यतौ सनामि कमले विष्णो स्थितो ब्रह्मा प्रजापति दृष्ट्वा तावसुरो चोग्रो प्रसुप्तं च जनार्दनं तुष्टावयोगनिद्रां तामेकाग्रतस्थितः विबोधनार्थाय हरेर्हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितसंहारकारिणीं निद्रां भगवतीं विष्णो रतुलां ते स प्रभो ब्रह्मोवाच त्वं स्वाहा त्वं सदा त्वमेव षट्कारा सुरात्मिका स्वदा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका सदा अर्धमात्रा सदा नित्या यानुचार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी प्रा त्वेतद्धार्ते विश्वं त्वेतत्सृज्यते जगत् त्वेतत्पालते देवी त्वमस्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वमस्थितिरूपा च पालने तथा सङ्गृहितरूपा ते जगतोषजगन्मे महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय भावनि कालरात्रि महारात्रि मोहरात्रि से दारुणा तुम श्री स्वम ईश्वरी तुम ह्री स्तुम प्रतिर्बोध लक्षणा लज्जा पुष्टि धातुष्टि तुम शांति शांति रेव च खटकिनी शूलिनी घोरा खटकिनी चगनी तथा शंकनी जापनी बाण कुंडलीधा सौम्या सौमित्रा शेष सौम्य व्यस्त सुंदरी परापरणा परमा त्वमेव परमेश्वरी यच किंचित क्वचित वस्तु सदसत्वाखिलात्मके तस्य सर्वस्या शक्ति सा तुम किम स्तुषे तदा यया त्वया जगत्सृष्टा जगत्पात्यति हो जगत् सोऽपि निद्रावसंदितः कस्त्वां स्तोतुमेश्वर विष्णु शरीरग्रहण मामेशान एव च कार्तास्ते तत्स्वां कस्तोत्रं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैः स्वरुदारे देवि सत्सुधा दुरादर्शावसरो मधुकैणवौ प्रबोधं च जगस्वामी नियतामचिरो लघु बोधश्च कृतमश्रन्त्वेतो महासुरौ ऋषिर्वाच एवं स्तुता तदा देवी तामसी तत्र वेदसा विष्णो प्रबोधनार्थाय निहन्तुं मधुकैणवौ नेत्रासिनाशिका बाहुहृदये व्यस्ततो रसः निर्गम्य दर्शने तस्थो ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकाणवे शयनात् ततः स ददृशे चतौ मधुकैणवौ दुरात्मानावतिवीर्यपराक्रमौ
क्रोध लक्ते चनावत तुम ब्रह्माणम जनितो द्यमो समुत्थाय ततस्ताभ्याम युदे भगवान हरि पंचवर्ष सहस्राणि बाहु प्रहरणो विभु तावपति बलोन्मत्तो महामाया विमोहितो उक्तवन्तो वरोस्मत्तो व्रियतामिति केशवम् श्री भगवान उवाच भवेतामति मे तुष्टो ममोऽद्याहो भावोऽपि किमन्येन वरेणात्र एतावद्धि वृतं मम ऋषिर्वाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्यताभ्यां गतितो भगवान् कमलेक्षणः आवां जहिन यत्रोर्विसलिलेन परिप्लुता ऋषिर्वाच तथेदुक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैचन्ये जगन्नीशीर्षितयो एवमेषा समुत्पन्ना ब्रह्मणा सत्त्वदा स्वयं प्रभावमस्या देव्यासो भूयः शृण्वदामि ते ओम। जय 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 श्री मार्कण्डेय पुराणे श्रावण्ये मन्वन्त्रे देवी महात्म्ये प्रथमोत्सव श्री जगदम्बार्पणमस्तु। सत्याः सन्तु यजमानस्य कामाः। द्वितीयोऽध्यायः। ओम मध्यमचरित्रस्य विष्णुर्ऋषिः महालक्ष्मीर्देवता उष्णिक्छन्दः शाकम्भरी शक्तिः दुर्गाबीजं वायुस्तत्त्वं यजुर्वेदः स्वरूपं श्रीमहालक्ष्मीप्रीत्यर्थं मध्यमचरित्रपाठे विनियोगः। ॐ अक्षस्रक् परसुं गदेषु कुलिशां पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चरम जलजां घण्टां सुराभाजनां शूलां पाशसुदर्शने च ददते हस्तैः प्रसन्नानना सेवे शरिभमरदिनी मेहमा लक्ष्मीं सरोजस्थिताम्। ओम महालक्ष्म्यै नमः। ओम ह्रीं ऋषिर्वाच देवासुरमभूतियुद्धं पूर्णमब्धशतं पुरा महिषेसुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवान् इन्द्रो भूर्महिषासुरः ततः पराजिता देवः पद्मयोनिं प्रजापतिं पुरस्कृतिगतास्तत्र यत्रेष करुणध्वजौ यथावृतं तयोस्तद्वन्महिषासुरचेष्टितं त्रिदशा कथयामासुर्देवाभिपविस्तरं सूर्येन्द्राग्निर्लेन्दूनामिमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति निराकृता सर्वे तेन देवगुणा भूयि विचरन्ति यथामर्त्या महिषेण दुरात्मना एतद्वः कथितं सर्वमुमरारिविचेष्टितं शरणं वः प्रपन्ना स्मो वदस्तस्य विचिन्तितां इत्थं निशम देवानामचान् श्रीमधुसूदनः चकारकोपं शम्भुश्च भ्रुकुटीकुटिलान्नौ ततोऽधिको पूर्णस्य चक्रणो वदनात्ततः निश्चक्रां महतेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैक्यं समगच्छत अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं दृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेव शरीरजम् एकस्तं तद्भून्नारी व्याप्तलोकत्रयं तुषा यद्भूचाम्भौं तेजस्तेनाजायतन्मुखं यामेन चाभुवन्केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं चेन्द्रेण चाभवत् वारुणेन च जङ्घोरो नितम्बस्तेजसा भुव ब्रह्मणस्ते सापाततदङ्गुल्योर्कतेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्ता सम्भूता प्राजापतेन तेजसा नयनत्रितयं यज्ञे तथा पावकतेजसा भ्रुवौ च सन्देहोस्तेजः श्रवणामनिलस्य च अन्येषां चैव देवानां शम्भोस्तेजसां शिवा ततः समस्तदेवानां तेजो राशिमुद्भवां तामि लोकमिदं प्रापुरमरामहिषार्दिताः शूलं शूलाद्विनिष्कृष्य ददर्शे चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्गं च वरुणः शक्तिं ददौ तस्येहुदासनः मार्तो दत्तवान् चापं बाणपूर्णे तथेषुजि वज्रमिन्द्रः समुत्पाद्य कुलिशादमराधिप ददौ तस्य सहस्राक्षो घण्टामेरावतात्कृजात् कालदण्डादिमोदण्डं पाशं चामुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलं समस्तरों कूपेषु निजरश्मीन् दिवाकरः कालश्च दत्तवान् खड्गं तस्य शर्म च निर्मलं शिरोदश्चामलं हारमजरे च ताम्बरे चूडामणिं तथा दिव्यं कुण्डले घटकानि च अर्धचन्द्रं तेजान् सर्वबाहुषु नूपुरौ विमलौ तद्वद्गरे वेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्य परशुं चाति निर्मलम् अस्त्राणि नेकरूपाणि तथा वेद्यं च दंशनम् अम्लानपङ्गजामालां शिरसुरसि चापराम् अथ दज्जलधिस्तस्य पङ्कजं चाति शोभनं हिमवान्वाहनं सिंहं रत्नानि विधानि च ददावशून्यं सुरयापानपात्रं दनाधिपः
शेषस्य शरणागेशो महामणि विभूषितम् नागारं ततोऽस्य दत्तः पृथ्वीमिमाम् अन्यैरपि सुरेर्देवी भूषणैरायुधे सदा सम्मानितान्नादो चहि साटा सम्मुर्मुः तस्यानादेन घोरेण कृष्णमापूरितं नभ अमायताति महता प्रसप्तो महानभूत् चुक्षुभूषकलालोकाः समुद्राश्च च गम्भीरे चचालवसुधा चेलुशकला च महीन्द्राः जयति देवा च मुदा तामोचो सिंहवाहिनीं तुष्टुर्मुनेश्चैना भक्तिनम्रात्मूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्य ममनारयः सन्नद्धा किल सैन्यास्ते समुत्तस्तुरुदाधाः आह क्वेति क्रोधादावाशमहिषासुरः अभ्यतावत्तं शब्दं शेषैर्सुरैर्वृतः स ददर्श ततो देवी व्याप्तलोकत्रयां तुषा पादाक्रान्त्या नृतभुवं किरीटोलिखिताम्बरां चोपिताशेषपातालां धनुर्जानी सुनेतां दिशो बहुसहस्रेण समन्ताद्व्यापसंस्थितां ततः प्रववृते युद्धं तया देव्यासुरद्विषां शस्त्रास्त्रैर्बहुधा मुक्तैरादिभिद्दिगन्तरम् महिषासुरसेनानि चिक्षुराको महासुरः युधे चामरस्थाने चतुरङ्गबलानितः रथानामे तैषड्भिर्गृह्राख्यो महासुरः अयुतायुतानां च सहस्रेण महानु पञ्चाशद्भिश्च नियुतैर्शिलोमा महासुरः अयुतानां स तैषड्भिर्वास्कुलो युधे रणे गजवायुसहस्रौ गैरनेकैः परिवारितः कृतो रथानां कोट्या च युद्धे तस्मिन्न युद्धितः विडालाख्यो युतानां च पञ्चाशद्भिर्तायुतैः युधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुतसोर् नागैर्हैर्वृताः युधौ संयुगे देव्याः स तत्र महासुराः कोटिकोटिसहस्रेस्तु रथानां दन्तिनां तथा हयानां च वृतौ युद्धे तत्राभून्महिषासुरः तोमरैर्बिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युधौ संयुगे देव्याः खड्गैः परशुपट्टिषैः केचित् पाशा तथा परे देवीं खड्गप्रहारे स्तु तेतां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राणि चण्डिका लीलय प्रतिच्छेद निःशस्त्रासवर्षिणि अनायस्तान्ना देवी स्तूयमाना सुरर्षिभिः मुमोचासुरदेहेषु शस्त्राणि चेश्वरी सोऽपि कृतो दुःसरतो देव्या वाहनकेसरी चतारासुरसैन्येषु वनेषु विहुतासन निःश्वासानुमुचेयाश्च युध्यमाना रणेऽम्बिका त एव सद्यः सम्भूता गणः शतसहस्रशः युधिस्ते परशुभिर्भिण्डिपालासि पट्टिषैः नाशयन्तो सुरगणान् देवी शक्तिपरङ्गिताः अवादयन्तपटहान् गणः सङ्घाः सदा परे मृदङ्गाश्च तदेवान्ये तस्मिन् युद्धमहोत्सवे ततो वे देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजगान महासुरान् पातयामाश्चैवान्यान् घण्टासन् विमोहितान् असुरान् भूयि पार्श्वेन बद्ध्वा चान्यान् कर्षयत् केचिद्विधा कृतास्तीक्ष्णैः खड्गपाते सदा परे विबोधिता निपातेन गदया भूषेरते वेमुश्च केचित् रुद्रं मुसलेन प्रसमताः केचिन्निपतिता भूमौ भिन्नासुरेण वक्षसि निरन्तरा सरोगेण कथा केचिद्रणाजिरे क्षीणानुकारिणः प्राणान् मुमुचु स्त्रितसाधनाः केषाञ्चित् भावच्छिन्ना चिन्नग्रीवा सदा परे शिरांसुपयतुर्न्येषां मन्ये मध्ये विदारिताः विच्छिन्नजङ्गास्त्वपरे पेतुर्व्या महासुराः एकभावक्षिचरणाः केचित् दिव्यादुधा कृताः छिन्नेऽपि चान्ये शिरसि पतितः पुनरुत्थिताः कबन्धायुधुर्देव्या गृहीत परमायुधाः नन्द्रितुश्चापरे तत्र युद्धे तु रिलयाश्रिताः कबन्धाच्छिन्नशिरसः खड्गशक्तिष्ठिपाणयः तिष्ठतिष्ठेति भाषन्तो देवी मन्ये महासुराः पातितैरथनागाश्वैरसुरैश्च वसुन्धरा भवत्तत्र यत्राभूत्समहारणः शोणितौगा महानद्यः सद्यस्तत्र प्रसुश्रुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां क्षणेन्तन्महासैन्यमसृणां तथाम्बिका निन्येक्षयम् यथावहिनि तृणदारुमहाचयं स च सिंहो महानादः मुत्सृजन्दुतकेसर शरीरेभ्यो मरारिणामशोनि विचिन्वति देव्या गणेश्च तैस्तत्र कृतं युद्धं महासुरैः यथेषां चतुर्षुर्देवः पुष्पवृष्टिमुचो देवी ॐ जय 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 श्रीमार्कण्डे पुराणे सावर्णिके मन्वन्त्रे देवी महात्म्ये द्वितीयोत्सवः तृतीय ध्यायः ओमोद्यद्भानुसहस्रकान्तिमरुणक्षो मां शिरो मालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामवीतिं वरां हस्ताब्जर्दतीं त्रिनेत्रविलसत् वक्त्रारविन्दश्रियाम् देवीं बद्धहिमांसुरत्नमुकुटां वन्दे रवीन्दस्थितां ॐ जगदम्बायै नमः ॐ ऋषिर्वाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानि चक्षुरः कोपाद्ययो योत्तमथाम्बिकां स देवीं सर्वर्षेण ववर्ष समरेसुरः यथा मेरुगृहे सृङ्गं तोयवर्षेण तोयदः तस्य चित्वा ततो देवी लीले अवसरोत्करान् जगान्तुर्गान् बाणैरिञ्चारं चैव वाजिनां चिच्छेद च धनुषद्यो ध्वजं चाति समुसृतं दिव्याद चैव गात्रेषु छिन्नधन्वानमाशुकैः सच्छिन्नधन्वा विरतो हताशो हतसारथे अभ्यतावतां देवीं खड्गचर्मधरोऽसुरः सिंहमाहत खड्गेन तीक्ष्णधारिण मूर्धनि आजगान्भुजे सभ्ये देवीमप्यति वेगवान् तस्या खड्गो भुजं प्राप्य पपाल न
अर्णपनंदन ततो जग्राशूलम स कोपाधरुण लोचन शिक्षेप ततस्तत्तो भद्रकाल्या महासुर जाज्वल्यमानं तेजो भीरविबिम्बिमाम्रात् दृष्ट्वा तदा पदच्छूलं देवी शूलममुञ्चत तच्छूलं सतदातेन नीतं स च महासुर हते तस्मिन् महावीरे महिषस्य समुपतौ विदारूढः चामरस्य सार्दनः सोऽपि शक्तिं मुमोचाथ ते व्यस्तामम्बिका द्रुतं हुङ्काराभ्यतां भूमौ पातयामास निष्प्रभां भग्नां शक्तिं निपतितां दृष्ट्वा क्रोध समन्वितः शिक्षेप चामरः शूलं बाणैस्तदभिराचिनत् तथा सिंहासमुत्पत्य गजकुम्भान्तरे स्थितः बाह्ययुद्धेन युद्धे तेनुच्चैः स्थितसारिणा युद्धमानौ ततस्तौ तु तस्मान्नागान्महीं गतौ युविधातेति संग्रब्धौ प्रहारे रति दारुणैः ततो वेगात् समुत्पत्य निपत्य च मृगारिणा करप्रहारिण शिरश्चामरश्च पृथक् कृतम् उदग्रश्चरणे देव्या शिला वृक्षादिभिरतः दन्तमुष्टितले चैव करालश्च निपातितः देवी कृता गदापाते चूर्णयामाशचोद्धतं वास्कलं बिन्दिपालेन बाणे साम्रं तदान्तकम् उग्रासमुग्रवीर्यं च तथैव च महाहनुम् त्रिनेत्रा च त्रिशूलेन जगान परमेश्वरी विडालस्यासिनाकायात् पातयामास वैशिरः दुर्धरं दुर्मुखं चोभौ शरेण्येम यक्षमयम् एवं संक्षेमाणे तु स्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान्गणान् काश्चित्तुण्ड प्रहारेण कुरक्षेपे सदा परान् लाङ्गूलताडिताश्चान्यान् शृङ्गाभ्यां च विदारितान् वेगेन काश्चित् परान्नादेन भ्रमणेन च निःश्वासपौनेनान्यान् पातयामास भूतले निपात्य प्रमथानेकमिपधावत सोऽसुरः सिंहमन्तु महादेव्या कोपं चक्रे तदोम्बिका सोऽपि कोपान् महावीर कुरक्षूर्ण महीतलः शृङ्गाभ्यां परतानुश्चाक्षिक्षेप च अनुनाद च वेगभ्रमणविक्षूणा महीतस्य बशीरत लाङ्गूलेना तश्चाब्धि प्लावयामास सर्वतः द्रुतशृङ्गविभिन्ना च खण्डं खण्डं युर्घनाः श्वासानिलासा शतशो निवेतुर्नवसोचलाः इति क्रोधसमात्मात् मापतन्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदाकरोत् सा चिप्त्वा तशवै पाशं तं बमन्द महासुरं तत्याजमाहिषं रूपं सोऽपि बद्धो महामृदे तथा सिंहो भोत्सद्यो यावत्यस्यामि काशिरः छिनत्ति तावत् पुरुषः खड्गपाणिरदृश्यत तत एवाशु पुरुषं चेत् सायिकैः तं खड्गचर्मणा सार्धं ततः शोभूर्महागज करेण च महासिंहं तं च कर्ष च गर्जत कर्षतस्तु करं देवी खड्गेन निर्गन्तत महासुरो भूयो माहिषमुपराश्रितः तथैव चोपयामाश त्रैलोक्यं सचराचरं तथा क्रुद्धा जगन्माता चण्डिकापानमुत्तमं पप पुनः पुनश्चैव जहाशारुणलोचना ननर्थ चासुरसोऽपि बलिभिरिमदोतत विषाणाभ्यां च चिक्षेप चण्डिकामृतिभूतलान् सा च तान् प्रहितास्तेन चूर्णयन्ति शरोद्ग्रैः उवाच तं मनोधूत मुग्रागाकुलाक्षरं देवी उवाच गर्ज गर्ज शृणमूढ मधु यावत् पिबाम्यहं मया त्वयि हतेत्रैव गर्ज चिन्त्याटु देवताः ऋषिर्वाच ये मुक्त्वा समुत्पत्य सारूढा तं महासुरं पादेनाग्रम कण्ठे च शूलेन नमताडयत् ततः सोऽपि पराक्रान्तस्तया निज मुखात्ततः अर्धनिष्क्रान्त एवासी देव्या वीरेण समृतः अर्धनिष्क्रान्त एवासो युद्धमानो महासुरः तया महासिना देव्या शिरश्चित्वा निपातितः ततो हाहाकृतं सर्वं दैत्यसैन्यं नाशतत् प्रहर्षं च परं जग्मुः सकला देवतागणः तुष्टुतां सुरा देवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो नन्द तुश्चाप्सरोगणाः ॐ जय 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 श्री मार्कण्डे पुराणे श्रावण्यके मन्वन्तरे देवी महात्म्ये तृतीयोत्सवः श्रीजगदम्बार्पणमस्तु सत्याः सन्तु यजमानस्य संकल्पोक्तकामाः चतुर्थोऽध्यायः ॐ कालाभ्रावां कटाक्षैररिकुलभयदां मौलिपद्मेन्दुरेकां शङ्खं चक्रं कृपाणं त्रिशिखमपि करे रुद्वहन्तीं त्रिनेत्रां सिंहस्कन्दादिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेद्दुर्गां जयाख्यां त्रिदश परिवृतां सेवितां सिद्धिकामयी ॐ सिद्धिकाम्यै नमः ॐ ऋषिर्वाच शक्रादयः सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तां तुष्टोः प्रणतिनां ऋषिरोधरान् सा वाग्भिः प्रहर्षपुलकोद्गमचारुदेहा देव्यायया ततमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिल देवि महर्षि पूज्यां भक्त्या नताः स्म विदधातु सुभानिसान यस्याः प्रभावमतुलं भगवानन्तो ब्रह्माहरश्च न हि वक्तुमलं बलं च सा चण्डिकाखिल जगत् परिपालनाय नाशाय चाशुभभयस्य मतिं करोतु
या श्री स्वयं सुकृतिना भवनेश्व लक्ष्मी पापात्मनाम कृतधियाम हृदये सुबुद्धि श्रद्धा सतां कुलजन प्रभवस्य लज्जातां त्वां नतात्म परिपालय देवि विश्वं किं वर्णयाम तव रूपमचिन्त्यमेतत् किं चातिवीर्यमसुरक्षय कारि भूरि किं चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देवि सुरदेवि गणाधिकेषु हेतुः समस्त जगतां त्रिगुणापि दोषेन ज्ञायसे हरिहरादिभिरप्य पारा सर्वाश्रयाखिलमिदं जगदंशभूतमव्याकृता हि परमा प्रकृतिस्त्वमाद्य यस्याः समस्त सुरता समुदीर्णेन तृप्तिं प्रयाति सकलेषु मघेषु देवी स्वाहा शिवै पितृगणस्य च तृप्तिहेतु रुच्चार्यसे त्वमत एव जनैः सदा च हेतुरिविचिन्त्य महाव्रता त्वमभ्यशेषेषु नियतेन्द्रिय तत्स्वसारैः मोक्षार्थभिर्मुनिभिरस्त समस्त दोषैर्विद्याशिता भगवती परमा हि देवी शब्दात्मिका श्रीमलर्घ्य जुषां निदानाम् उद्गीतरं पदपाठवतां च साम्नां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परिमातृहन्त्रे मेधासि देवी विदिता किल शास्त्रसारा दुर्गासि दुर्गभवसागरनोरसङ्गा श्रीकैटभारि हृदये कृतकृता दिवासा गौरी त्वमेव शशिमौलकृतप्रतिष्ठा ईशस्सहासममलं परिपूर्णचन्द्र बिम्बानुकारि कनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहृतमातरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी कुपितं प्रकुटीकरालमुद्यच्च शाङ्खशदृशच्छव्यन्न सद्यः प्राणान् मुमोच महिषस्तदेव चित्रं कैर्जीव्यते हुकुपितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाय सत्यो विनाशयति कोपवती कुलानि विज्ञातमेतदुने व्यदस्तमेतन्नीतं बलं श्रीपुलं महिषासुरस्य ते संवता जनपदेषु धनानि तेषां तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्तेव निवृतात्मज भृत्यधारा येषां सदाभ्युदयता भवति धर्माणि देवि सकलानि सदैव कर्माणि इत्यादृतः प्रतिदिनं सुकृते करोषि स्वर्गं प्रयाति सततो भवति प्रसादा लोकत्रयेऽपि फलदा ननु देवतेन दुर्गे स्मृता हर्षिभीतमशेषजन्तो स्वस्थैः स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारणिका त्वदन्या सर्वोपकारकरणाय सदार्धचित्ता एभिर्हतैर्जगतुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापं सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तो मद्वेति नून महितान् विनिहंसि देवि दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरान् निसूयत्प्रणोषि शस्त्रं लोकान् प्रयान्तु रिपोऽपि हि शस्त्रपूता इत्थं मतिर्भवति तेष्वपि तेति साध्वी खड्गप्रवाणिकरौ स्फुरणः सतोग्रैः शूलाग्रकान्तिनिमेन दिशोऽसुराणां यन्नागता विलयमन् श्रमदिन्दुखण्ड योग्यानं तव विलोकयतां तदेतत् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथेतद् विचिन्त्यमनुल्यमन्यैः वीर्यं च हन्त्र हृतदेव पराक्रमाणां वैरिष्वपि प्रकटितेव दया त्वयेतं केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकारति हारि कुत्र चित्ते कृपा सबननिष्ठरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि न किलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीतं दिवं रिपुगणा भवमप्यपास्तमस्माकमुन्मदसुरारिभवं नमस्ते शूलेन पायि नो देवी पायि खड्गेन चाम्बिके घण्टासुनेन पायि चापजानि सुनेन च प्राच्यां रक्ष प्रतीचां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मलो शूलस्य उत्तरस्यां तदेश्वरि सौम्यानि यानि रूपाणि त्रैलोके विचरन्ति ते यानि चात्यर्थघोराणि तैरक्षास्मात् तथा भुवं खड्गशूलगदारीणि यानि चास्त्राणि तेऽम्बिके करपल्लौ सङ्गीनि तैरस्मान् रक्षशर्द ऋषिर्वाच एवं स्तुता सुरैर्दिभ्यः कुसुमैर्नन्दनोद्भवैः अर्चिता जगदां धात्री तथा गन्धानुलेपनैः भक्त्या समस्त त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुनान् देवी उवाच प्रियतां त्रिदशा सर्वे यदस्मत्तोऽपि वाञ्छितं देवा ऊचुः भगवत्या गतं सर्वं न किञ्चिदवशिष्यते यदयं नियतः शत्रुरस्माकं महिषासुर यदि चापि रोदे यस्त्वयास्माकं महेश्वरी संस्मृता संस्मृता त्वं नो हिंसेता परमापदः यस्मर्त्यस्तवैरे विश्वां स्तोष्यतिमलानने तस्य वित्तर्दिभुवैर्धन्धारादिसम्पदां वृद्धैस्मत्प्रसन्ना त्वं भयेथा शरदाम्बिके ऋषिर्वाच इति प्रसादिता देवैर्जगतोऽर्थे तदात्मनः भद्रकाली बभूवान्तर्हिता नृप इत्येतत् कथितं भूपौ सम्भूता सायता पुरा देवी देवशरीरेभ्यो जगत्त्रैः तैषिणी पुनश्च गौरी देहा सा समुद्भूता यथाभवत्
वधाय दुष्ट दैत्यानां तथा शुम्भनिशुम्भयो रक्षणाय च लोकानां देवानां उपकारिणी तच्छ्रुत्वा मया ख्यातं यथावत् कथयामि ते। ह्रीं ओम जय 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 श्री मार्कण्डे पुराणे श्रावणिके मन्वन्त्रे देवी महात्म्ये चतुर्थोत्सवः श्री जगदम्बार्पणमस्तु। सत्याः सन्तो यजमानस्य संकल्पोक्तकामाः। पञ्चमोऽध्यायः। ओम अस्य श्री उत्तर चरित्रस्य रुद्र ऋषिः महासरस्वती देवता अनुष्टुप छन्दः भीमा शक्तिः भ्रामरी बीजं सूर्यस्तत्वं सामवेदः स्वरूपं महासरस्वती प्रीत्यर्थे उत्तर चरित्र पाठे विनियोगः। ध्यानम् ओम घंटाशूलहला निशंक मुसले चक्रं धनु सायकं हस्ताब्जे दधतिं घनात विलसत सीतांशुतुल्य प्रभा गौरी देह समुद्भवां त्रिजगता आधारभूता महा पूर्वामत्र सरस्वती मनुभजे शुम्भादिदैत्यार्दिनी। ओम महासरस्वत्यै नमः। ओम क्लीम ऋषिरुवाच पुरा शुम्भनि शुम्भाभ्याम असुराभ्याम सचीपते त्रैलोक्यम यज्ञ भाग चरता मदपलाश्रयात तावेव सूर्यतां तद्वदधिकारं तथेन्दवं कौबेरमथ याम्यं च चक्राते वरुणस्य च तावेव पवनर्धिं च चक्रतुर्वहनिकर्म च ततो देवाः निर्धूता भ्रष्टराजाः पराजिताः हृताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्य पराजितां तयास्माकं वरो दत्तो यथापत्सु स्मृता किलाः भवतां नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरं जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुः देवा ऊचुः नमो देव्यै महादेव्यै शिवायै शतनं नमः। नमः प्रकृते भद्रायै नियताः प्रणता स्मदां रौद्रायै नमो नित्यायै गौर्यै धात्रे नमो नमः ज्योतिष्णाय चेन्द्ररूपिण्यै शुकायै शतनं नमः। कल्याणे प्रतामृद्धे सिद्धे कुर्मो नमो नमः नैऋत्ये भूप्रदान लक्ष्मे सर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै साराये सर्वकारण्ये ख्याते तथैव कृष्णायै धूम्रायै शततं नमः। अतिसौम्यादिरौद्राये नतासस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्य कृते नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेति विधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुतारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु
सर्वया रूपेण संस्थिता नमस्तस्य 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 नमो नमः या देवी सर्वभूतेषु तुष्टि रूपेण संस्थिता नमस्तस्य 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 नमो नमः या देवी सर्वभूतेषु मातृ रूपेण संस्थिता नमस्तस्य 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 नमो नमः या देवी सर्वभूतेषु भ्रांति रूपेण संस्थिता नमस्तस्य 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 नमो नमः इंद्रियाणाम अधिष्ठात्री भूतानां जाग्रतेषु या भूतेषु तमतस्य व्याप्ति देव्ये नमो नमः चित्त रूपेण या कृष्णमेतद् व्याप्य सदा जगत् नमस्तस्य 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 नमो नमः स्तुतासुरे पूर्वमवीष्ट संत्रया तथा सुरेन्द्रेण दिने सुदेविता करोतु सा नः शुभे दुरेश्वरी शुभानि भद्राणि विहन्तु चापद या साम्प्रतं चोद्धत दयति तापितैरश्माभिरीशा च सुरे नमस्ते या च स्मृता तत्क्षणमेव हन्ति न सर्वा पदो भक्ति विनम्रमूर्तिमे ऋषिर्वाच एवं स्तवादि उक्तानां देवानां तत्र पार्वती कृष्णात्मभ्याययोतो ये जाह्नव्या नृपनन्दन सा प्रवीतान् सुरान् शुभ्रोर्भवद्भिः स्तुयते त्रिका शरीरकोश तश्चाशासमुद्भूता प्रवीच्छिवा स्तोत्रम् मम एतत् क्रियते संवदेति निराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः शरीरकोशाद्यत्तस्याः पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु तलो लोकेषु गीयते तस्यां निर्गतायां तु कृष्णा भूत्साऽपि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डो मुण्डश्च भृत्यो शुम्भनिशुम्भयो ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा ताभ्यास्ते श्री महाराज भासयन्ति हिमाचलं नैवताद्रि क्वचिद् रूपं दृष्टं केनचिदुत्तमं गायतां कापि सौ देवी क्रियतां चासुरेसुर श्रीरत्मति चार्वङ्गी द्योतयन्तीति शस्तुषा सा तु तिष्ठति दैतेन्द्र तां भवान् द्रष्टुमर्हति यानि रत्नानि मणयो गजाश्वादिनि वै प्रभो त्रैलोक्य तु समस्तानि साम्प्रतं भान्ति ते गृहे ऐरावत समानीतो गजरत्नं पुरन्दरात् पारिजात तनुश्चायं तथैवोच हि स्रवाहय विमानम् हंस संयुक्तमेतत् तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदासीद् वेदशोद्भुतं निधिरेष महापद्मः समानीतो धनेश्वरात् किञ्जल्किनीं ददौ चाभ्यर्माला ममनान पङ्कजां छत्रं ते वारुणं गेहे काञ्चनस्रापि तिष्ठति तथायं चन्दनवरो यः पुरासीत् प्रजापतेः मृत्योरुत्क्रान्तिता नाम शक्तिरीशत्वहर्ता पाशासलिलराजश्च भ्रातस्तौ परिग्रहे निशुम्भस्याब्दि जाताश्च समस्ता रत्नजातय भग्निरपि ददौ तुभ्यम् अग्निशौचे च वाससि एवं दैतेन्द्ररत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमेषा कल्याणि त्वया कस्मान्न गृह्यते ऋषिर्वाच निशम्येति वच शुम्भ सतता चण्डमुण्डयोः प्रेषयामा सुग्रीवं दूतं देव्या महासुरम् इति चेति च वक्तव्या सा गत्वा वचनान् मम यथा चापेति सम्प्रीत्या तथाकारं त्वयालवो स तत्र गत्वा यत्रास्ते शैलो देशे तु शोभने सा देवी तां ततः प्राह श्लक्षणं मधुरया गिरा दूत उवाच देवी दैत्येश्वर शुम्भ त्रैलोके परमेश्वरः दूतोऽहं प्रेषितस्तेन त्वत्सकाशम्यागतः अभ्याहताज्ञा सर्वासु यः सदा देवयोनिषु निर्जिता किल दैत्यारिः सहिताः शरणसुत मम त्रैलोक्यमखिलं मम देवावशानुगाः यज्ञभागानहं सर्वानुपाश्नामि पृथक् पृथक् त्रैलोक्यवररत्नानि मम वश्यानि शेषतः तथैव गजरत्नं च हृत्वा देवेन्द्रवाहनं क्षीरोदामृतोद्भूतमश्रुरत्नं ममामरैः उच्चैः स्रवससंज्ञं तत्प्रपत्य समर्पितं यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूतां त्वां देवि लोके मन्यामहे वयं सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयं मां वामवापि निशुम्भमुरुविक्रमं भज त्वं चञ्चलापाङ्गी रत्नभूता शिवय्यतः परमेश्वरमत्वं प्राप्स्यते मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतामृज इत्युक्ता सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्राय एदं धारयते जगत् देवी उवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्वयोदितं त्रैलोक्याधिपति शुम्भो निशुम्भश्चापि तादृशः किं त्वत्र यत् प्रतिज्ञातं मिथ्या तत्क्रियते कथं श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो मां जयति सङ्ग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिपदो लोके समे भर्ता भविष्यति तथा गच्छतु शुम्भोऽत्र निशुम्भो वा महासुरः मां जित्वा किं त्रीणात्र पाणिं गृह्णातु मे लघु दूत उवाच अवलिप्तासिमेवं त्वं देवि ब्रूहि ममाकृत त्रैलोकैकमास्तिष्ठे दग्रे शुम्भनिशुम्भयो अन्येषां विदैत्यानां सर्वे देवान् वैयुधि तिष्ठन्ति सम्मुखे देवि किं पुनः स्त्री त्वमेकिका इन्द्राद्या सकला देवास्तस्तुरेषां न संयुगे शुम्भादीनां कथं तेषां स्त्री प्रयास्यसि सम्मुखं सा त्वं गच्छ मयेवोक्ता पार्श्वं शुम्भनिशुम्भयोः केशाकर्षण निर्धूत गौरवामागमिष्यसि देवी उवाच एवमेतत् बले शुम्भो निशुम्भश्चादि वीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा स त्वं गच्छ मयोक्तं ते यदेतत् सर्वमादृतः तदा चक्ष्वा सुरेन्द्राय स च युक्तं करोतु तत् ॐ जय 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 श्री मार्कण्डे पुराणे श्रावण्यके मन्वन्तरे देवी महात्म्ये पञ्चमोत्सवः श्री दुर्गार्पणमस्तु सत्याः संयजमानस्य संकल्पोक्तकामाः।
षष्ठोऽध्यायः ध्यानम् ॐ नागादीश्वरवेष्टरापणिपणोत्तं सोरुरत्नावली भास्वदेहलतां देवाकरनिभां नेत्रत्रयोद्भासितां मालाकुम्भकपालनीरजकरां चन्द्रार्धचूडाम्बरां सर्वज्ञेश्वरभैरवाङ्कनिलयां पद्मावतीं चिन्तये ॐ पद्मावत्ये नमः ॐ नमश्चण्डिकायै ॐ ऋषिरुवाच इत्याकर्ण्यवचो देव्या सदूतो मर्षपूरितः समाचष्ट समागम्य दैत्यराजाय विश्वरात् तस्य दूतस्य तद्वाक्यमाकर्ण्यासुरार्थतः सक्रोधः प्रादैत्यानामधिपं धूम्रलोचनम् हे धूम्रलोचनास्वत्वं स्वसैन्य परिवारितः तामानय बलाद्वष्टां केशाकर्षणविह्वलां तत्परित्राणतः कश्चिद् यदि उत्तिष्ठते परः सहन्तव्यो मरोवापि यक्षो गन्धर्व एव ऋषिर्वाच तेनाज्ञप्त सतः शीघ्रं सदैत्यो धूम्रलोचन कृतषष्ट्या सहस्राणाम् असुराणां कृतं ययौ स दृष्ट्वा तां ततो देवीं तुहिना जल संस्थितां जगादोच्चैः प्रयाहीति मूलं शुम्भनि शुम्भयो न चेत् प्रीत्यादि भवति मद्भर्तारमुपेशति ततो बलान्यामेष केशाकर्षणमि बलां देवी उवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नयसि मामेवं ततः किं ते करोम्यहं ऋषिर्वाच इत्युक्तः स शोभ्य दावत्तामसुरो धूम्रलोचनः हुङ्कारेणैव तं भस्मा सा चकाराम्बिका ततः अथ क्रुद्धं महासैन्यमसुराणां तथाम्बिका ववर्षशायकैस्तीक्ष्णे तथा शक्तिपरस्वतैः ततो दुर्ततः कोपात् कृत्वा नादं सुभैरवं पपातासुरसेनायां सिंहो देव्या स्ववाहन काश्चित् करप्रहारेण दैत्यानासेन चापरान् आक्रम्य चाधरेण न्यान् सजगान महासुरान् केषाञ्चित् पाठयामास नखैकोष्ठानि केसरी तथा तलप्रहारेण सुरान् स्वीकृतवान् पृथक् विच्छिन्न बाहुशिरस कृतासेन तथा परे पपौ चरुध्रं कोष्ठादन्येषां तत्केसर सर्वं चयं नीतं महात्मना तेन केसरिणा देव्या वाहनेनातिगोपिना श्रुत्वा तं सुरं देव्या निहतं धूम्रलोचनं बलं च चयितं कृष्णं देवी केसरिणा ततः चुकोपदैत्याधिपति शुम्भ प्रस्फुरिताधर आज्ञापयामाश चतौ चण्डमुण्डो महासुरौ हे चण्ड हे मुण्डबलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सास्मानीयतां लघु केशेष्वाकृष्मद्वा वा यदि वः संशयो युधि तदा शेषायुधे सर्वैरुसुरैर्विनिहन्यतां तस्यामतायां दुष्टायां सिंहे च विनिपातते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामताम्बिकाम् ॐ जय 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 श्री मार्कण्डे पुराणे श्रावणके मन्वन्त्रे देवी महात्म्ये षष्ठोत्सवः सप्तमोऽध्यायः ध्यानम् ॐ ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्ते काङ्घ्रीं सरोजे शशिशकलधरां वल्लकीं वादयन्तीं कहलारापद्मालां नियमितविलसचोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासिबालाम् ॐ मातङ्ग्यै नमः ॐ नमश्चण्डिकायै ॐ ऋषिर्वाच आज्ञप्तास्ते ततो दैत्या चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेता ययुरभ्युद्गतायुधाः ददृशुस्ते ततो देवीमीषद्दाशां व्यवस्थितां सिंहोपरिस्थिते सङ्गे महति काञ्चने ते दृष्ट्वा तां समादात्यो मध्यमं चक्रुरुदिताः आकृष्टचापासिधरास्तथान्ये तत्समीपकाः ततः कोपं चकारो चैरम्बिका नान्दीं प्रति कोपेन चाशा वदनं वशीवर्णमभूतदा भ्रकुटे कुडला तस्यालाटफलकादृतं कालीकरालवदनां निःश्रान्तासिपाषिणी विचित्रखड्वाङ्गधरा नरमाला विभूषणा दीपचर्मपरिधाना शुष्कमांसातिभैरवा अतिविस्तारवदना जिह्वालनभीषणा निमग्नारक्तनयना नादापूर्तिमुखा सा वेगेनाभिपतिता घातेन महासुरान् सैन्ये तत्र सुरारिणामुक्षय तद्बलं पार्श्वग्राहाङ्कुशग्राही योदगण्डा समन्वितान् समादायक हस्तेन मुखे चिक्षेपवारणान् तथैव च योदं दुर्गैरथं सारथनासः निक्षिपोत्रे दर्शने सर्वयन्ति दिवैरवम् एकं जग्राह केशेषु ग्रीवायां चापरं पादेनाग्रम चैवान्य मुनिसान्यं पोथयत् तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथा सुरैः मुखेन जग्रारुषा दर्शनैर्मतितान्यपि
बलिनाम तत्फलम सर्वश्रुणाम दुरात्मनाम ममरता भक्षाताडा असिनाता केचित केचित गर्वांगताड़िता जगमुर्विनाशम सुरादंताग्राभ्यता तथा क्षणेन तत्फलम सर्वश्रुणाम निपात दृष्ट्वा चंडोपि दुद्रावताम कालिमिति भीषणाम सर्वशेन महाभीमे भीमाक्षिं तामहासुर साधयामा चक्रे च मुंड क्षिप्ते सहस्रश तानि चक्राणि नेकानि विषमानानि तन्मुखं बभुर्यथार्कबिम्बानि शुभूनि कनोदरं ततो जासातिरुषा भीमं भैरवनादिनी कालीकरार वक्त्रांतर दुर्दर्श दशनोज्ज्वला उत्थाय च महासिंहं देवी चण्डमधावत गृहीत्वा चास केशेषु शिरस्ते नासिनाचनत् अत मुण्डोऽपि धावत् तां दृष्ट्वा चण्डं निपाततम् तमप्यपात यद्भूमौ सा खड्गाभियतं रुषा अत शेषं तथा सैन्यं दृष्ट्वा चण्डं निपाततम् मुण्डं च महावीर्यं दिशो भेदे भयातुरं शिरश्चण्डश काली च गृहीत्वा मुण्डमेव च प्राहप्रचण्डाटः स मिश्रमभ्येत चण्डिकां मया तवा त्रोपहृतौ चण्डमुण्डो महापशु युद्धेके स्वयं शुम्भं निशुम्भं च हनिषसि ऋषिर्वाच तामानीतौ ततो दृष्ट्वा चण्डमुण्डो महासुरौ वाचकालीं कल्याणी ललितं चण्डिकावच यस्माच्चण्डं च मुण्डं च गृहीत्वा तमुपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यसि ॐ जय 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 श्री मार्कण्डे पुराणे रावणिके मन्वन्तरे देवी महात्म्ये सप्तमोत्सवः सत्यः सन्तु यजमानस्य संकल्पोक्तकामाः अष्टमोऽध्यायः ध्यानम् ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूके रहमित्येव विभाववे भवानी ॐ भवान्यै नमः ॐ नमः चण्डिकायै ॐ ऋषिर्वाच चंडे च नियते दैते मुंडे च विनिपातते बहुलेषु च सैन्येषु चैतेषु सुरेश्वरः ततः क्रोधपराधीनः चेता शुम्भ प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः अद्य सर्वबलैर्दैत्याः षडशीतिरुदायधाः कम्मूनां चतुरशीतिर्निर्यान्दुसबलैर्वृताः कोटिवीर्याणि पञ्चाशत् सुराणां कुलानि वै शतं कुलानि धौम्राणां निर्गच्छन्तु माज्ञया कालकादौरदा मौर्या कालकेया सदासुराः युद्धाय सज्जा निर्यान्तु आज्ञया तुरता मम इत्याज्ञाप्य सुरपति शुंभो भैरव शासन निर्जगा महासैन्य सहस्रैर्बहुभिर्वृत आयान्तं चण्डिका दृष्ट्वा तत्सैन्यवत् भीषणं ज्ञातुनैः पूरयामास धरणी गगनान्तरं तदा सिंहो महानाद मतीवान् कृतवान् नृप घण्टासुनेन तन्नाद मम्मिका चोपभृङ्गयत् धनुर्जा सिंह घण्टानां नादा पूरितमुखा निनादैर्भीषणे काली जिज्ञे विस्तारितान्न तं निनादमपसृत्य दिते सैन्ये चतुर्दिशं देवी सिंहस्तदा काली सरोषैः परिवारिता एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषां भवाय मर सिंहानामति वीरबलान्विताः ब्रह्मेश गो विष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो निष्क्रम्य तद्रूपे चण्डिकाम्ययोः यस्य देवस्य अद्रूपं यथा भूषणवाहनं तद्वदैः तच्छक्तिरसुनायोधमायो हंसक्तिमानाग्रे साक्षसूत्रकमण्डलोः आयाता ब्रह्मणः शक्तिर्ब्रह्माणि शापिधीयते शारुडा त्रिशूलवरधारिणि महायुवले अप्राप्ता चन्द्रेखा विभूषणा कौमारीशक्तिहस्ता च मयूरवरवाहना योद्धमव्यायो दैत्या नम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिर्गरुणो परिसंस्थिता शङ्खचक्र गदासारं खड्गहस्ताभिपाह्यो यज्ञवारामतुलं रूपं याभिप्रतो हरेः शक्तिः साप्याय तत्र वाराहीं विप्रतीतनुं नारसिंही नृसिंहस्य विप्रति सदृशं वपुः प्राप्ता तत्रष्टाक्षेप क्षिप्तनक्षत्रसङ्गतिः वज्रहस्ता तथैवेन्द्री गजराजोपरिसृता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा ततः परिवृतस्ताभिरीशानो देवशक्तिभिः हन्यन्तां सुराशीघ्रं मम प्रीत्याः चण्डिकां ततो देवी शरीरात् तु मिनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शतनिनादिनी सा च धूम्रजटिलमीशानमं पराजिता दूततुं गच्छ भगवन् पार्श्वं शुम्भनि शुम्भयोः ब्रूहि शुम्भं निशुम्भं च दानवावति गर्वितौ ये चाने दानवस्तत्र युद्धाय समुपस्थिताः त्रैलोकमिन्द्रो लभतां देवः सन्तो हविर्भुजः यूयं प्रयात पातालं यदि जीवितुमिच्छत बलावले पादत चेद्भवन्तो यदुकाङ्क्षिणः तदा गच्छत् लिप्यन्तु मच्छिवा पिठदेनवः यतो नियुक्तो दौत्येन तया देव्या श्वः स्वयं शिवदूतीति लोकेऽस्मि तथा साख्यातिमागता तेऽपि श्रुत्वा वचो देव्या सर्वाख्यातं महासुराः अमरसापुरता जग्मुर्यात्र कात्यायनीस्थिताः ततः प्रथमेवाग्रे शरशक्तिष्टिवृष्टिभिः ववर्षुरुद्धतामर्षास्तां देवी मम नारयः सा च तान् प्रयतान् बाणान् शूलशक्तिपरस्वतान् चिच्छेदिल्यालनाध्वात्म धनुर्मुक्तेर्महेषुभिः तस्या कृतस्तदा काले शूलपातविदारितान् खड्वाङ्गपोथिताचारीन् कुर्वति व्यचरतदा कमण्डलुजलाक्षेप हतवीर्यानतौ ब्रह्माणि चाकरौ शत्रून् येन स्मधावति
तथा चक्रेण वैष्णवी दैत्यांजगान कौमारी तथा शक्त्यादि गोपना इंद्रिय कुलशपातेन शतशो दैत्य दानव पेतुर्विदार्ता पृथ्व्यां रुधिरोग प्रवर्षिण तुंड प्रहार विद्वस्ता दक्षिणाग्रक्षत वक्षस वरामूर्त्या नपतश्चक्रेण च विदारिता नखैर्विदार्ता चान्यामक्षयन्ति महासुरान् नारसिंही चाराजौ नादापूर्ण दिगंबरा चंडाटः शैरसुरः शिवदूतिभिदूषिता पेतु पृथ्व्यां पतितास्ताश्च खादाथ सातदा इति मातृगणं क्रुद्धं नर्तयन्तं महासुरान् दृष्ट्वाभ्युपायैर्विविधैर्नेचुरदेवारि सैनिकाः पलायन परान् दृष्ट्वा दैत्यान् मातृगणान्दितान् योद्धुमभ्यायौ क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यां तत्मानस्तदासुरः युधे स गदा पाणिनिन्द्रशक्त्या महासुरः ततश्चेन्द्रिय स्ववज्रेण रक्तिबीजमताड्यत् कुलिशेना तस्यासु बहुसुश्राम्रसोतं समुत्तस्तुस्ततो योधास्तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीराद् रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीरिबलविक्रमाः ते चापि युधुस्तत्र पुरुषा रक्तसम्भवः समं मातृभृत्युग्र शस्त्रपातादिभीषणं पुनश्च वज्रपातेन चतमश्च शिरो यदा उवाह रक्तपुरुषा ततो जाता सहस्रशः वैष्णवीसमरेचेन चक्रेणाभिजिगानः गतया ताडयामाश ऐन्द्रितं सुरेश्वरं वैष्णवीचक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्राणैर्महासुरैः शक्त्या जगान कौमारी वाराही च तथाशिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं स चापि गतया दैत्यः सर्वा एवाहन पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपात यो वै रक्तौघस्तेन संच्छतशोऽसुराः तैश्चासुरासृक्सम्भूतैरसुरैः सकलं जगत् व्याप्तमासीत् ततो देवा भयमाजग्मरुत्तमं तान् विषयणान् सुरान् दृष्ट्वा चण्डिका प्राह सत्पुरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु मच्छस्त्रपात सम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दोः प्रतिच्छ त्वं वक्त्रेणानेन वेगिना वक्षन्ति चररणे तदुत्पन्नान् महासुरान् एवमेष चयं दैत्यः क्षीर्णरक्तो गमिष्यति वक्ष्यमाणास्त्वया चोग्रा न चोत्पत्स्यन्ति चाबरे इत्युक्त्वा तां ततो देवी शूलिनाभिजिगान्तं मुखेन काली जगृहे रक्तबीजस्य शोणितं ततोषावाजगानाथ गतया तत्र चण्डिकां न चाशावेदनां चक्रे गदा पातोल्पिकामपि तस्याः तस्य देहात् तु बहु सुस्राम शोणितं यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्गता एषा रक्तपातान् महासुराः ताश्च खादाथ चामुण्डा पपोतस्य च शोणितं देवी शूलेन वज्रेण मारण शरीरदृष्टिभिः जघान रक्तबीजं तं चामुण्डा पीत शोणितं सपपात मही पृष्ठे शस्त्रसङ्ग समाहत नीरक्त महीपाल रक्तबीजो महासुरः ततस्ते हर्तमतुल मवा पुस्त्रिदशा नृप येषां मातृगणो जातो ननर्ता शृङ्गमदोधत ओं जय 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 श्री मार्कण्डे प्रांगणे सामवर्णिके मन्वन्त्रे देवी महात्म्ये अष्टमोत्सव श्री जगदम्बार्पणमस्तु सत्या सन्तु यजमानस संकल्पोक्त कामाः नवमोऽध्यायः ध्यान ओम बंदोक कांचन निभाम रुचिराक्ष मालाम पाशां कुशोच वरदाम निज बाहु दंडई बिभ्राण मिंदु सकला भरणं त्रिनेत्रां अरदाम्बिकेश मनीषां वपुराश्रयामि ओम अर्धनारीश्वर्ये नमः ओम नमश्चण्डिकायै ओम राजोवाच विचित्रमिदमाख्यातं भगवन् भवता मम देव्याचरित महात्म्यं रक्तबीजवदाश्रितं भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातते चकार शुम्भो यत्कर्म निशुम्भश्चाति कोपनः ऋषिर्वाच चकार कोपमतुलं रक्तबीजे निपातते शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाह्वे हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधावन्नि शुम्भोत मुख्यासुरसेनया तस्याकृतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टोष्टपुटाः क्रुद्धा हन्तुं देवीम् पायुः आजगा महावीर शुंभोभि स्वबलैर्वृत निहंत चंडिका कौपात कृत्वा युद्धम तो मातृभि तथो युद्धमतीवासी देव्या शुंभ निशुंभयो सर्वर्षमतीवोग्रम मेघयोरिवर्षदो चिच्छेदास्तान श्रास्ताभ्याम चंडिका श्वशरोत्क्रैः ताड़यामा चांगेषु शस्त्रोगैर सुरेश्वरो निशुंभो निषदम खड्गम चर्म चाताय सुप्रभम अताड़न मूर्धनि सिंहम देव्या वाहनमुत्तमम ताड़िते वाहने देवी चुरप्रेणासि उत्तमम निशुंभश्याशु चिच्छेद चर्म चापेष्ट चंद्रगम छिन्ने चर्मण खड्गे च शक्तिम चिक्षेप सोऽसुरः तामप्यसुदिदा चक्रे चक्रेणा मुखागतां कोपात्मातो निशुम्भोऽथ शूलं जग्राह दानवः आयातं मुष्टिपातेन देवी तच्चापि चूर्णयत् आविद्यात् गतां सोऽपि चिक्षेप चण्डिकां प्रति सापि देव्यात् शूलेन भिन्ना भस्मत्वमागता ततः परश्वस्तं तमायान्तं दैत्यपुङ्गवम्
आहत्य देवी बाणो गैरपातयत भूतले तस्मिन् प्रदे भूमौ शुम्भे भीम विक्रमे प्रातर्यतेव संक्रुद्ध प्रययो हन्तुमम्बिकां सरथस्तथात्युच्चैर्गृहीत परमायुधैः भुजैरष्टा विरतुले व्याप्याशेषं भवौ नमः तमायान्तं समालोक्य देवी शङ्खमवादयत् या शब्दं चापि धनुषश्चकारातियुदोसां पूरयामाशकुभो निर्घण्टासुनेन च समस्तदैत्यसैन्यानां तेजोपदविधायिना तथा शृङ्गो महानादेस्त्याजिते महामदैः पूरयामाश गगनं गां तथैव दिशो दश तथा काली समुत्पत्य गगनं स्वां ताडयत् कराभ्यां तन्निनादेन प्राक्षुनास्ते तिरोहिता अट्टाटा शमशिवं शिवदोति चकारः तैः शब्दैसुरास्त्रेषु शुम्भकोपं परम्ययो दुरात्मस्तिष्ठतिष्ठेति व्याजहारांबिका यदा तदा जयति भीतं देवैराकाशनस्थितैः शुम्भेनागत्या शक्तिर्मुक्ता ज्वालातिभीषणा वनिकूटाभासा निरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्त्रयं निर्घातनी स्वनोघोरो जितवान् वनीपरे शुम्भमुक्तान्सनान् देवी शुम्भस्तत्प्रहितान्सनान् चिच्छेत्सुरैरुग्रैः शतशोतसहस्रशः तथा शाचण्डिकाकृद्धा शूलेनाभिजिगान्तं सततापिहतो भूमौ मूर्छितो निपातः ततो निशुम्भः सम्प्राप्य चेतनामातकार्मुकः आजिगान्सरैर्देवीं कालीं केशरिणं तथा पुनश्च कृत्वा बाहूनामयुतं धनुजेसुरः चक्रायुधेन दितिजच्छादयामाश्चण्डिकां ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी चिच्छेदनानि चक्राणि स्वशरैशाकाशतान् ततो निशुम्भो वेगेन गदा माताय चण्डिकां अभ्यतावत् वैहन्तं दैत्यसेना समावृतः तस्यापत एवाशो गदां चिच्छेद चण्डिका खड्गेन शितधारेण चूलं सदा दधे शूलहस्तं समायान्तं निशुम्भ ममरार्दनं हृदि बिभ्यादशूलेन वेगा विद्येन चण्डिका भिन्नशितशूलेन हृदयानि श्रुतोपरः महाबलो महावीर्यस्तिष्ठेति पुरुषो वदं तस्य निष्क्रामतो देवी प्रहस्यस्वनवत्ततः शिरश्चिच्छेद खड्गेन ततोषावपतद्भुवि तथा शृङ्गस्य खादो ग्रं दष्ट्राक्षुण शिरोधनाम् असुरास्ता तथा काली शिवदूति तथा परान् कौमारशक्तिनिर्भिन्नः केचिन्नेषुर्महासुराः ब्रह्माणि मन्त्रभूतेन तो येनान्ये निराकृतः माहेश्वरी त्रिशूलेन भिन्ना पेतु सदा परे वारायितुण्डघातेन केचित् चूर्णीकृता भुवि खण्डं खण्डं च चक्रेण वैष्णव्या दानवाकृताः वज्रेण चन्द्रि हस्ताग्रविमुक्तेन तथा परे केचिद् विनेश्वरसुराः केचिन् नष्टा महाहवात् भक्षिता चा परे काली शिवदूती मृगाधिपैः ॐ जय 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 श्री मार्कण्डेय पुराणे श्रावणके मन्वन्त्रे देवी महात्म्ये नमोत्सवः सत्यः सन्तु यजमानस्य संकल्पोक्त कामाः दशमोऽध्यायः ध्यान ओम उत्तप्त हेम रुचिराम रविचंद्रवहनी नेत्रां धनुशरयुताङ्कुशपाशशूलम् रम्येर्भुजैश्च ददतीं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि धृतेन्दुलेखाम् ॐ कामेश्वर्यै नमः ॐ नमश्चण्डिकायै ॐ ऋषिर्वाच निशुम्भं निहतं दृष्ट्वा भ्रातृणं प्राणसंवितं हन्यमानं बलं चैव शुम्भ क्रुद्धो ब्रवीद्वचः बलावलेपा दुष्टे त्वं मा दुर्गे गर्वमावह अन्यासां बलमाश्रित्य युद्धसे याति मानिनि देव्युवाच एकैवाहं जगत्यत्र द्वितीया काममापरा पश्येता दुष्टमय्येव विशन्त्यो मद्विभूतयः ततः समस्तास्तादेव्यो ब्रह्माणि प्रमुखालयं तस्या देव्या सनौ जग्मुरेकैवासीतदाम्बिका देव्युवाच अहं विभूत्या बहुभिरेरूपैरिदास्थिता तत्सङ्कृतं मय्येकैव तिष्ठाम्याजो भव ऋषिर्वाच ततः प्रववृते युद्धं देव्या शुम्भश्च चोभयो पश्यतां सर्वदेवानामसुराणां च दारुणं सर्वर्षैश्चितैः शस्त्रैस्तथास्त्रैश्चैव दारुणैः तयोर्युद्धमभूद्भूय सर्वलोकभयङ्करम् दिव्यानिस्त्राणि शतशो मुमुचेयानि ताम्बिका भवञ्जतानि दैत्येन्द्रस्तत्प्रतिघातकर्तृभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी भवन्ति लीले एवोग्र हुङ्कारोच्चारणादिभिः ततः सरसतैर्देवी माच्छायत सोऽसुरः सापि तद्गुपिता देवी धनुश्चिच्छेति चेषुभिः छिन्ने धनुषि दैतेन्द्रस्तथा शक्तिमथा दिदे चिच्छेति देवी चक्रेण तामप्यशकरे सदा तथा खड्गमुपादाय शतचन्द्रं च भानुमत् अभ्यतावत् तदा देवीं दैत्यानमतिपेशुरः तस्यापतत एवाशो खड्गं चिच्छेत चण्डिका धनुर्मुक्तैः शतैर्बाणे चर्मचार्ककरामलम् अतः स्वसतदा दैत्य छिन्न धन्वा विसारथि चक्रामुद्गरं घोरमम्बिका निधनोद्यतः चिच्छेदापततस्तस्य मुद्गरं निषितैः शरैः तथापि शोभे तावत् तामुष्टिमुद्यम्य वेगवान् हृदय दैत्यपुङ्गवः देव्यास्तं चापि सा देवी तलेनोरस्य ताडयत् तलप्रहाराभ्यतो निपातमहीतले स दैत्यराज सहसा पुनरेव तथोत्थितः उत्पत्ति च प्रक्रियोच्चैर्देवीं गगनमाश्रितः तत्रापि सा निराधारा युधे देन चण्डिका नियुद्धं केतदा दैत्यश्चण्डिका च परस्परं चक्रतो प्रथमं सिद्ध मुनिविस्मयकारकं ततो नियुद्धं शुचिरं कृत्वा तेनाम्बिका सह उत्पात्य भ्रामयामाश चिक्षेप धरणीतले सक्षिप्तोऽपि धरणीं प्राप्य मुष्टिमुद्यमिवेगितः अभ्यतावत् दुष्टात्मा चण्डिका निधने च
रक्षया तमायांतम ततो दैति सर्वदेव जनेश्वरम जगत्या पातयामास भित्वा शूलेन वक्षसि सकतासोपपातोर्भ्यां देवीशूलाग्र वीक्षत चालयन्तकलां प्रथमीं साब्दद्वीपां सपर्वतां तथा प्रसन्नमखिलं नेते तस्मिन् दुरात्मनि जगत्स्वास्थ्यमतीवाप निर्मलं चाभवन्नव उत्पातमेघा शूलका ये प्रागा संस्ते समयुः सर्तो मार्गवाहिन्य तथा संस्तृत्रपातते ततो देवगणः सर्वे हर्ष निर्भरमानसा बभूनिहते तस्मिन् गन्धर्वालिलितं जगुः अवादयस्तथैवान्ये न नृतुश्चाप्सरोगणाः वहु पुण्या तथा वाता सुप्रभो भूद्दिवाकरः जज्ज्वलुश्चाग्निः शान्ताः शान्ता दिग्जनितस्वनाः ओं जय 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 श्री मार्कण्डे पुराणे श्रावण्यके मन्वन्त्रे देवी महात्म्ये दशमोत्सवः सत्याः सन्तु यजमानस्य सङ्कल्पोक्तकामाः एकादशोऽध्यायः ध्यान ॐ बालरवे द्युतिमेन्दुकिरीटां तुङ्गकुचां नयनत्रयोयोक्तां स्मेरमुखे वरदाङ्कुशपाशा भीतिकरां प्रभजे भुवनेशीम् ओम भुवनेश्वर्यै नमः ओम नमश्चण्डिकायै ओम ऋषिर्वाच देव्याः ते तत्र महासुरेन्द्रेशेन्द्राः सुरावह्नि पुरोगमास्ता कात्यायनीं तुष्टो वरिष्ठलाभाद्विका शिवक्त्राब्ज विकासिताः देवी प्रपन्नार्ति हरे प्रसीद प्रसीद मातर जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाय विश्वं त्वमीश्वरि देवि चराचरस्य आधारभूता जगतस्त्वमेका मही स्वरूपेण स्थितासि अपां स्वरूपस्थितया त्वयेतदाप्यायते कृष्णमलङ्गवीरे त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परिमासि माया सम्मोहितं देवि समस्तमेतत्त्वं वै प्रसन्ना भुवि मुक्तिहेतु विद्या समस्तास्तव देवि भेदा स्त्रियः समस्ता सकला जगत्सु त्वयेकया पूरितमं वयेतत्काते स्तुतिस्तव्य परा परोक्ति सर्वभूताय दा देवि स्वर्गमुक्तिप्रदायिनि त्वं स्तुता स्तुतैका वा भवन्तु परमुक्तयः सर्वस्य बुद्धि रूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गते देवी नारायणी नमोस्तुते कलाकाशादिरूपेण परिणामप्रदायिनी विश्वस्योपरतौ शक्ते नारायणी नमोस्तुते सर्वमङ्गलमङ्गले शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते सृष्टिस्थितिविनाशानां सत्यभूतेषु नाथिनि गुणाश्रये गुणमये नारायणी नमोस्तुते शरणागतिनाथ परित्राणपरायणे सर्वस्यार्थे देवी नारायणी नमोस्तुते हंसक्तिमानस्ते ब्रह्माणि रूपधारिणि कौशाम्बचरिके देवी नारायणी नमोस्तुते त्रिशूलचंद्राधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणी नमोस्तुते मयूरकुटवृते महाशक्तिधरे नभुगे कौमारी रूपसंस्थाने नारायणी नमोस्तुते शंखचक्र गदासारं गृहीत परमायुधे प्रसीद वैष्णवी रूपे नारायणी नमोस्तुते गृहीतोग्र महाचक्रे दष्टोद्रद्वसुन्दरे वरारोपणि शिवे नारायणी नमोस्तुते नृसिंहरूपेण उग्रेण हन्तुं दैत्यान् कृतोदमे त्रैलोक्यत्राणसहिते नारायणी नमोस्तुते किरीटिनी महावज्रे सहस्रयनोज्ज्वले वृत्रप्राण हरे जयन्द्री नारायणी नमोस्तुते शिवदूती स्वरूपेण हतदित्य महाबले घोररूपे महारावे नारायणी नमोस्तुते दष्ट्राग्रालवदने शिरोमाला विभूषणे चामुण्डे मुण्डवदने नारायणी नमोस्तुते लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टिश्वते ध्रुवे महारात्रि महाविद्ये नारायणी नमोस्तुते मेधे सरस्वतीवरे भूतिपाप्रवितामसि नियते त्वमृषीदेशे नारायणी नमोस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयव्यस्त्राय नो देवी दुर्गे देवी नमोस्तुते एतत्ते वदनं सौम्यं लोचनत्रय भूषितम् पातुनासरभीतिभ्यः कात्यायनी नमोस्तुते ज्वालाकरान्मत्युग्रामशेषासुरसूदनं त्रिशूलं पातु नो भीतिर्भद्रकाली नमोस्तुते हिनस्तिदैत्य तेजांसे सुनिना पुर्यादिगत् सा घण्टा पातु नो देवी पापेभ्यो न सुतानिव असुरासृगसापङ्क चर्चितस्ते करोज्ज्वलः शुभाय खड्गो भवतु चण्डिके त्वामृता वयं रोगान् शेषान् पहन्ति तुष्टारुष्टा दुःखामान् सकलान् भीष्टान् त्वामाश्रितानां नृपन्दनानां त्वामाश्रिताय श्रतां प्रयान्ति एतत्कृतं यत्कथनं त्वयाद्य धर्माद्विषां देवि महासुराणां रूपैरनेकैर्बहुधात्मूर्तिं कृत्वा मिगेतत् प्रकरोति कान्या विद्याशुशास्त्रेषु विवेकदीपेष्वाद्येषु वाक्येषु चिकाद्वदन्या मम त्वगर्तेति महान्धकारे विभ्रामयत्ते तत्ति विश्वं रक्षांसि यत्रोग्रविशाचिनागा यत्रारयोदस्य बलानि यत्र दावानलो यत्र तदाब्धिमध्ये तत्र स्थिता त्वं परिभाषि विश्वं विश्वेश्वरी त्वं परिभाषि विश्वं विश्वात्मिका धारयसीति विश्वं विश्वेशवन्द्या भवन्ति विश्वाश्रया ये त्वयि भक्तिनम्राः देवी प्रसीद परिपालेनोर्भीते नित्यं यथा सुरपदा दधुनैव सद्यः पापानि सर्वजगतां प्रशमं नयासु उत्पातपाकजनिता च महोपसर्गान् प्रणतानां प्रसीद त्वं
त्रैलोक्यवासनामी डे लोकानां वरदा भो देवी उवाच वरदाहं सुरगणा वरम यन्मनसेच्छत तं मृणुद्धिं प्रयच्छामि जगदामुपकारकं देवावोचो सर्वापादापशमनं त्रैलोक्यशाकलेश्वरी एवमे त्वया कार्यमस्मद्वैरविनाशनं देवी उवाच वैवस्वतेन्द्रे प्राप्ते अष्टाविंशतिमे युगे शुम्भो निशुम्भश्चैवान्या उत्पत्स्येते महासुरो नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्तौ नाशयिष्यामि विन्ध्याचल निवासिनी पुनरप्यतिरोत्तरेण रूपेण पृथ्वीतले अवतीर्य हनिष्यामि वैपरिचितान् सुदानवान् भक्षयन्त्याश्च तानुग्रान् वैपरिचितान् महासुरान् रक्तादन्ता भविष्यन्ति दाढिमी कुसुमोपमाः ततो मां देवताः स्वर्गे मर्त्यलोके च मानवाः स्तुवन्तोऽप्या हरिष्यन्ति सत्तं रक्तदन्तिका भूयश्च तत्र वार्षिक्या मनामृष्ट्या मनामहि मुनिवेशंसदा भूमौ सम्भविष्यामि यो निजा ततः शते नेत्राणां निक्षिष्यामि न मुनिं कीर्तयिष्यन्ति मनुजः शताक्षीमिति मां ततः ततोऽहमखिलं लोकमात्मदेह समुद्भवैः भरिष्यामि सुरासाकैरावृष्टे प्राणधारकैः साकम्बरीति विख्यातिं तदा यास्याम्यहं भुवि तत्रैव च वदिष्यामि दुर्गमाक्यं महासुरं दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले रक्षांशि भक्षयिष्यामि मुनिना त्राणकारणात् तदा मामुदयः सर्वे स्तोष्यन्त्या नम्रमूर्तयः भीमादेवीति विख्यातं तन्मे नाम भविष्यति यदा रुणाक्षत्रैलोक्ये महाबाधां करिष्यति तदाहं रामरूपं रूपं कृत्वा सङ्घे षट्पदं त्रैलोक्यश्वेतार्थाय वदिष्यामि महासुरं भ्रामरिति च मां लोका सदा स्तोष्यन्ति सर्वतः यत्थं यदा यदावादा दानवोत्था भविष्यति तदा तदावतीर्याहं करिष्यामि न संशयम् ॐ जय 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 श्री मार्कण्डे पुराणे श्रावण्यके मन्वन्त्रे देवी महात्म्ये एकादशोत्सवः श्रीजगदम्बार्पणमस्तु सत्याः सन्तु यजमानस्य संकल्पोक्तकामाः द्वादशोऽध्यायः ध्यान ॐ विद्योदाम समप्रभा मृगपते स्कन्दस्थितां भीषणां कन्याभिकरवालकेट विलसत् हस्ताभिरासेवितां हस्ते चक्रगदासिकेटविशिखाश् चापं गुणां तर्जने विभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे ॐ दुर्गादेव्यै नमः ॐ नमश्चण्डिकायै ॐ देव्युवाच एभिस्तवैश्च मां नित्यं स्तोष्यति असमाहितः तस्याहं सकलाम्बाधां नाशिष्यामि संशयं मधुकैडवनाशं च महिषासुरघातनं कीर्तयिष्यन्ति ये तद्वद्वदं शुम्भनिशुम्भयोः अष्टम्यां च चतुर्दश्यां नवम्यां जयकुचेतसः श्रोसन्ति जयो ये भक्त्या मम माहात्म्योत्तमं न तेषां दुष्कृतं किञ्चित् दुष्कृतो ता न चापदः भविष्यति न दारिद्र्यं न चैवेष्टवियोजनं शत्रुतो न वयं तस्य दस्यतो वा न राजतः न शस्त्रानलतो योगात् कदाचित् सम्भविष्यति तस्मान् मम तन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्तेन हि तत् उपसर्गान् शेषासु महामारी समुद्भवान् तथा द्रुविदमुत्पापं माहात्म्यं समये मम यत्र तत्पठते सम्यक् नित्यमायतने मम सदा न तद्विमोक्षामि सान्निध्यं तत्र मे स्थितं बलिप्रदाने पूजायाम् अग्निकार्ये महोत्सवे सर्वं मे तच्चरितमुच्चार्यं श्रापमेव च जानता जानता वापि बलिपूजां तथा कृतां प्रतिशिष्याम्यहं प्रीत्या वह्निहोमं तथा कृतं शरत्काले महापूजा क्रियते या च वार्षिकी तस्यां मे तन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वापादावनिर्मुक्तो धनधान्यसुधान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः श्रुत्वा मे तन्माहात्म्यं तथा चोत्पत्तयः शुभाः पराक्रमं च युद्धेषु रिपोः संशयं याति कल्याणं चोपपद्यते नन्ददे च कुलं पुंसां माहात्म्यं मम शरणवतां शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने गृहपीडासु चोग्रासु माहात्म्यं शृणुयान् मम उपसर्गाः समं याति गृहमीडासु दारुणाः दुःस्वप्नं च निवेदिष्टं सुस्वप्नमुपजायते बालग्रहाभिभूतानां बालानां शान्तिकारकं सङ्घाद्वेदे च नृणां मैत्रीकरणम् उत्तमं दुर्वृत्तानां शेषाणां बलहानिकरं परं रक्षोभूत पिशाचानां पठनादेव नाशनं सर्वं मे तन्माहात्म्यं मम सन्निधिकारकं पशुपुष्पार्घ्य धूपे च गन्धदीपे तथोत्तमैः विप्राणां भोजनैर्होमैः प्रोक्षणीयैरहन्निशम् अन्यच्च विधैर्भोगैः प्रदानैर्वत्सरेण्या प्रीतिर्मे क्रियते शास्मिन् सकृत् सुचरिते श्रुते श्रुतं हरिति पापानि तथा रोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु चरतं यन्मे दुष्टनेत्यनिवर्हणं तस्मिन् श्रुते वैरकृतं भयं पुंसां न जायते युष्माभिः स्तुतयो याच्च याच्च ब्रह्मर्षिभिः कृताः ब्रह्मणा च कृतास्तास्तु प्रयच्छन्ति शुभां मतिम् अरण्ये प्रान्तरे वापि दावाग्निपरिवारतः तस्य बिर्वावृतः शून्ये
गृहीपो वा गृहीतो वापि शत्रुभिः सिंह व्याघ्रानुयातो वा वने वावन हस्तिभिः राज्ञा कृतेन चाज्ञप्तो बद्ध्यो बन्धगतोऽपि वा आघूणितो वा वातेन हस्तितः पोते महाणवे पतत्सु चापि शस्त्रेषु संग्रामे विषदारुणे सर्वाबाधासु घोरासु वेदनाभ्यर्थितोऽपि वा स्मरन् ममेतच्चरतं नरो मुचेत शङ्कटात् मम प्रभावा सिंहाद्यादस्यो वैरणस्तथा दूरादेव पलायन्ते स्मृतश्चरतं मम ऋषिर्वाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैवान्तरधीयत तेऽपि देवानिरातङ्कः स्वाधिकारान् यथा पुरा यज्ञभाग्भिजः सर्वे चक्रुर्मिहितः रयः दैत्याश्च देव्यानि हते शुम्भे देवरिपो विधि जगद्विध्वंसिनी तस्मिन् मोग्रे तुलविक्रमे निशुम्भे च महावीर्ये शेषा पातालमायुः एवं भगवती देवी सा नित्या पुनः पुनः शम्भुवि कृते भूपौ जगतः परिपालनं तयेतन्मोह्यते विश्वं तय से विश्वं प्रसूयसे सा याचिता च विज्ञानं तुष्टारिद्धिं प्रयच्छति व्याप्तं तयेतत् सकलं ब्रह्माण्डं मनुजेश्वरो महाकाल्या महाकाले महामारी स्वरूपया सैवकाले महामारी सैव सृष्टिर्भौत्यजा स्थितिं करोति भूतानां सैवकाले सनातनी भवकाले नृणां सैव लक्ष्मीर्वृद्धिप्रदा गृहे सैवाभावे तदा लक्ष्मीर्विनाशायोपजायते स्तुता शम्भुजिता पुष्पैर्धूपगन्धादिभिस्तथा ददाति वित्तं पुत्राश्च मतिं धर्मे गतिं सुमाम् ॐ जय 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 श्री मार्कण्डे पुराणे श्रावणिके मन्वन्त्रे देवी महात्मे द्वादशोत्सवः श्रीजगदम्बार्पणमस्तु सत्याः सन्तु यजमानस्य संकल्पोक्तकामाः त्रयोदशोऽध्यायः ध्यान ॐ बालार्कमण्डलाभासां चतुर्बाहुं त्रिलोचनां पाशाकुशवराभीतिर्धारयन्तीं शिवां भजे ॐ शिवायै नमः ॐ नमश्चण्डिकायै ॐ ऋषिर्वाच एतत्ते कथितं भूपौ देवी माहात्म्यमुत्तमम् एवं प्रभावा सा देवी ययेदं धारते जगत् विद्या तथैव क्रियते भगवद्विष्णुमाया तया त्वमेष वैश्यश्च तथैवान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे तां वै महाराज शरणं परमेश्वरीम् आराधिता सैव नृणा भोगस्वर्गापवर्गदा मार्कण्डे उवाच इति तस्य वचः श्रुत्वा सुरथ सरणाधिप प्रणिपत्य महाभागं तं ऋषिं संशितव्रतं निर्वीणोति ममत्वेन राजापहरणेन च जगाम सद्यस्तपसे स च वैश्व महामुने सन्दर्शनार्थ मुम्बाया नदी पुलिन संस्थितः स च वैश्यस्तपस्ते वे देवी सूक्तं परं जपन् तौ तस्मिन् पुलिने देव्याः कृत्वा मूर्तिं महीमहीं अर्हणां चक्रतुस्तस्य पुष्पधूपाग्नितर्पणैः निराहारौ यताहारौ तन्मनस्कौ समाहितौ दधतुस्तौ बलिं चैव निजगात्रासुरगुक्षितम् एवं समाराधयतो स्त्रिभिर्वर्षरितात्मनोः परितुष्टा जगद्धात्री प्रत्यक्षं प्राचण्डिका देव्युवाच यत्प्रार्थते त्वया भूपौ त्वया च कुलनन्दन मत्तस्त प्राप्यतां सर्वं परितुष्टात् दामि तत् मार्कण्डे उवाच ततो वव्रे नृपो राजमविभ्रंशन्निजन्मनि अत्रैव च निजं राज्यं हतशत्रुबलं बलात् सोऽपि वैशस्ततो ज्ञानं वव्रे निर्वीणमानसः ममेत्यहमिति प्राज्ञः सङ्गविच्युतिकारकं देवि उवाच स्वल्पैर्होवे नृपते स्वं राज्यं प्राप्स्यते भवान् हत्वा रिपूनस्खलितं तौ तत्र भविष्यति मृतश्च भूय सम्प्राप्य जन्मदेवाद्विवसत श्रावणिको नाम मनुर्भवान् भूयि भविष्यति वैश्यवर्यस्त्वया यश्च वरस्मत्तोऽभिवाञ्छितः तं प्रयच्छामि संसिद्धे तव ज्ञानं भविष्यति मार्कण्डे उवाच इति दत्त्वा तयोर्देव्यथाभिलषितं वरं बभूवान्तर्हिता सत्यो भक्त्या ताभ्यां विष्णुता एवं देव्या वरं लब्ध्वा सुरथ क्षत्रियशुभ सूर्याजन्मसमासाद्य श्रावणनिर्भविता मनुः एवं देव्या वरं लब्ध्वा सुरथ क्षत्रियशुभ सूर्याजन्मसमासाद्य श्रावणनिर्भविता मनुः क्लीं ॐ जय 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 श्री मार्कण्डे पुराणे श्रावणिके मन्वन्त्रे देवी महात्म्ये त्रयोदशोत्सवः श्रीजगदम्बार्पणमस्तु सत्याः सन्तु यजमानस्य संकल्पोक्तकामाः प्रसन्ना भव वरदा भव बोले जगदम्बा मैया की जय।